హరే కృష్ణ వైష్ణవ ప్రార్థన శ్రీ శ్రీ గురువాష్టకం. సంసారదావానలీడలోక త్రణయ కారుణ్య గణగణత్వం ప్రాప్తస్య కళ్యాణ గుణార్ణవస్య వందే గురో శ్రీచరణారవిందం. महाप्रभो कीर्तन नृत्य गीता वादित्यमान्यान् मनसोरसेन रोमाञ्चकं श्रुतरङ्गबाजो वन्दे गुरो श्रीचरणारविन्दं. श्रीविग्रहाराधन नित्यनाना शृङ्गारतन्मान्दिरमर्जनादो युक्तस्य भक्तस्य नियुञ्जतोऽपि वन्दे गुरो श्रीचरणारविन्दं. चतुर्विधा श्रीभगवत्प्रसादो स्वादन्नतृप्तान् हरिभक्तसङ्गान् कृत्यैव तृप्तिं भजता सदैव. वन्दे गुरो श्रीचरणारविन्दं. श्रीराधिका माधवयोरपार माधुर्यलीला गुणरूपनाम्नं प्रतीक्षणास्वादनलोलुपस्य वन्दे गुरो श्रीचरणारविन्दं. निकुञ्जयूनोरतिकेलिसिद्धै यायालिभिर्योक्तिरपेक्षणीया तत्रादिदक्षादतिवल्लभस्य वन्दे गुरो श्रीचरणारविन्दं. साक्षाद्धरित्वेन समस्तशास्त्रै रुक्तस्तथा भाव्यत एव सद्भिः किन्तु प्रभोर्यः प्रिय एव तस्य. वन्दे गुरो श्रीचरणारविन्दं. यस्य प्रसादात् भगवत्प्रसादो यस्य प्रसादन्नागति कुतोऽपि दायं स्तुवस्तस्य यायस्त्रिशास्त्यं. वन्दे गुरो श्रीचरणारविन्दं. हरे कृष्णा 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 हरे हरे हरे